रामनामवनारिणे रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। आञ्जनेयं महावीरं ब्रह्मविष्णु शिवात्मकं करुणाकरपोषात्मं रामदूतं नमाम्यहम्। ॐ तत्संयोगावृणीमये गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्वरः स्वस्तिर्वाणिशील्यः ऊर्ध्वं जगातु वेषजम् शं नो अस्मधिपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादो समूमिं विश्वतो वृत्ता अत्यद्यशुदशाङ्गुलम् पुरुष एवेदं सर्वम् यद्भूतं यच्च मह्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽध्यायागुञ्जपूरुषाः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्थबुधैपुरुषाः पादोऽस्येह भवात्मनः ततो विश्वज्जक्रावतो साशनानशने अभि तस्माद्भिराडधायताम् विराजो अधिपूरुषः सधातो अत्यरिच्यवस्थाद्भूमिमतो वराः तत्पुरुषेण अविशाः देवायज्ञमतन्वता वसन्तोऽस्यासिदाज्यम् ग्रीष्मेभ्यः शरद्नवेः सप्तास्यासम् परदयाः त्रिसप्तः समिदा कृताः देवायज्ञम् तन्वाराः अवधृणपुरुषम् वशम् तम् यज्ञम् परीक्ष प्रोक्षम् न पुरुषम् जातमग्रतः तेन देवायज्ञन्ता साध्यावशेषे तस्माज्ञान्यम् जानी नैव जानी न जाने दक्षिणो लक्ष्मणो यस्या वामे जनकात्मजा पुरतो मार्गर्यस्य तम् वन्दे रघुनन्दनौ लोकाभिरामम् रणरङ्गधीरम् राजीवनेत्रम् रघुवंशनाथौ कारुण्यरूपम् करुणाकरन्तम् श्रीरामचन्द्रम् शरणम् प्रपद्ये मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठौ वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शरणम् प्रपद्ये कूजन्तम् राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविताशाकम् वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यो भर्जनम् भवबीजानामार्जनम् सुखसम्पदाम् तर्जनम् यमदूतानम् रामामेति गर्जनम् रामो राजमणि सदा विजेते रामम् रमेशम् वदे रामेणाभिहता निशाचरमुजमु रामाय तस्मै नमः रामानास्ति प्रायणम् परतरम् रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरारिणे।